शनिवार्या शनिस्तोत्रम्। यः पुरा राष्ट्रभ्रष्टाय नलाय प्रददौ किल स्वप्ने शौरिः स्वयं मन्त्रम् सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यम् नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतम् नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवमानसत्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गेय कौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय पठेत् तस्य शौरीकृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिवार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राष्ट्रभ्रष्टाय नलाय प्रददौ किल स्वप्ने शौरिः स्वयं मन्त्रम् सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यम् नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतम् नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवमानसत्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गेय कौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय पठेत् तस्य शौरीकृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिवार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राष्ट्रभ्रष्टाय नलाय प्रददौ किल स्वप्ने शौरिः स्वयं मन्त्रम् सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यम् नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतम् नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवमानसत्त्वे। फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गेय कौशिकस्यापि पिप्लादो महामुनिः। शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः। शौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय पठेत् तस्य शौरीकृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया। कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान्। तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राष्ट्रभ्रष्टाय नलाय प्रददो किल। स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम्। छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय। स्मृत्वा रहस्यं भुवमानसत्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गेय कौशिकस्यापि पिप्लादो महामुनिः। शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः। शौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय पठेत् तस्य शौरीकृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया। कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान्। तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राष्ट्रभ्रष्टाय नलाय प्रददो किल। स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम्। छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय। स्मृत्वा रहस्यं भुवमानसत्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गेय कौशिकस्यापि पिप्लादो महामुनिः। शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः। शौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय पठेत् तस्य शौरीकृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राष्ट्रभ्रष्टाय नलाय प्रददौ किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवमानसत्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गेय कौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः। शौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय पठेत् तस्य शौरीकृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राष्ट्रभ्रष्टाय नलाय प्रददौ किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवमानसत्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गेय कौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः। शौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय पठेत् तस्य शौरीकृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान्। तस्य दुःखा विनश्यन्ति सुखसौभाग्यं वर्धते। यः पुरा राष्ट्रभ्रष्टाय नलाय प्रददौ किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवमानसत्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गेय कौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय पठेत् तस्य शौरीकृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिवार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यं वर्धते। यः पुरा राष्ट्रभ्रष्टाय नलाय प्रददौ किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवमानसत्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गेय कौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय पठेत् तस्य शौरीकृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिवार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यं वर्धते। यः पुरा राष्ट्रभ्रष्टाय नलाय प्रददौ किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय। स्मृत्वा रहस्यं भुवमानसत्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गेय कौशिकस्यापि पिप्लादो महामुनिः। शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः। शौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय पठेत् तस्य शौरीकृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया। कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिवार्याया नित्यं जपति यः पुमान्। तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राष्ट्रभ्रष्टाय नलाय प्रददौ किल। स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम्। छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय। स्मृत्वा रहस्यं भुवमानसत्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गेय कौशिकस्यापि पिप्लादो महामुनिः। शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः। शौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय पठेत् तस्य शौरीकृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया। कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिवार्याया नित्यं जपति यः पुमान्। तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते।